Thank you.
గౌరమ్మని కూడా మధ్యలో లేదు. गुरुभ्यो नमः। हरिः ओम्। गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजभिर्वाजनीपति धीनाम विक्रियवतु श्रीमहासरस्वती नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः
गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया उद्दीप्यस्वजातवेदो बह्रन्निरृतिं मम वशोकुष्ठमह्यमावह जीवनं च दिशो दिशा दीपदेवताभ्यो नमः। दीपान् नमस्कारः। समस्त सर्वोपचार पूजान् समर्पयामि। नीलु चलतु अपवित्र पवित्र वा सर्वावस्थांगतोऽपि वा यस्मरेतु पुण्डरीकाक्षं सवाक्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। हस्तं प्रक्षाल्य आचम्य केशवाय नमः। ओं नारायणाय नमः। ओं माधवाय नमः। हस्तं प्रक्षाल्य आचम्य केशवाय नमः। केशवाय नमः। नारायणाय नमः। माधवाय नमः। हस्तं प्रक्षाल्य गोविंदाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। शङ्करशराय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। ध्वक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः ये तेषां विरोधेन ब्रह्मकर्मसमारभे प्राणायामं ओं भूः प्रीत्यर्थम शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे अर्कपुरी महापुण्यक्षेत्रे श्रीनागेश्वरसहित अनसूया महादेव्याः सन्निधौ अस्मिन् वर्तमानेन व्यावहारिकजान्तरमानेन प्रभवादिषष्ठिसंवत्सराणां मध्ये स्वस्ति श्रीपराभवनाम संवत्सरे उत्तरायणे वसन्तऋतो वैशाखमासे शुक्लपक्षे पौर्णम्यां वासरः वासरस्तु भृगुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मकरविशेषविशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थम अर्कपुरी पुण्यक्षेत्रे विराजमानायाः जगज्जनन्याः प्रेमामृतवर्षिण्याः ब्रह्मांड वंशभावन्याः श्री नागेश्वरार्धांगिलक्ष्म्याः श्री अनसूया महादेव्याः दिव्यानुग्रहसिद्ध्यर्थम अर्कपुरी विराजमानायाः दयामूर्त्याः श्री हैमवती महादेव्याः दिव्यानुग्रहसिद्ध्यर्थम नागेश्वर स्वामी देवतामुद्दिश्य नागेश्वर स्वामी देवता प्रीत्यर्थम परसिद्धिविनायक स्वामी देवतामुद्दिश्य परसिद्धिविनायक स्वामी देवता प्रीत्यर्थम श्री विश्वजननी परिषद शाश्वत सर्वतोमुखाभिवृद्ध्यर्थम समस्त सौभाग्य सिद्ध्यर्थम विश्वशांति संवर्ध्यर्थम सकल कल्याण प्राप्त्यर्थम सर्वारिष्ट सर्वोपद्र निवारणार्थम मातृपूजकानां मातृसेवकानां मातृदिव्यनाम तत्पराणां सर्वेषाणां सहकुटुम्बानां सकल शुभ फलावाप्यर्थम अखंडायुरारोग्यैश्वर्याभिवृद्ध्यर्थम सकल सत्फलावाप्यर्थम लोक कल्याणार्थम भक्ति ज्ञान वैराग्य सिद्ध्यर्थम सनातन धर्म परिरक्षणार्थम सनातन धर्म विश्वव्याप्त्यर्थम श्री अनसूया महादेव्या नागेश्वर सहित अनसूया महादेव्या दिव्य कल्याण महोत्सवांगत्वेन प्रथम दमिते श्री सूक्त विधानेन यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूजांच करिष्ये अक्षत्र नीलो वदिलिपेट्टानु करिष्ये तदंग कलशाराधन आवाहनं करिष्ये कलशे गंध पुष्पाक्षतैरभ्यर्चा कलशस्य मुखे विष्णुकण्ठेर्दशवासतः मूले तत्र स्थितो ब्रह्मा मध्ये मातृणा स्मृताः मुक्षोदशाग्रा सर्वे सप्तद्वीपा वसुन्धरा अर्ग्वेदोऽथ यजुर्वेद सामवेदोऽख्यधर्मणः अङ्गैष्टसहिता सर्वे कलशामसमाश्रिताः आकलशे सुधावत् पवित्रे प्रशिच्यते मुख्यैर्यज्ञे च वर्धते आपो वा इदकं सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपो नमापो मृतमाप स्मरणापो विरणाप स्मरणापश्चन्द्यागुष्यापो ज्योतिगुष्यापो यजुगुष्यापो सत्यमाप सर्वा देवता आपो भूद्भवस्वराप ओं श्रीयनिरय गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं आयान्तु श्री अनसूया समेत नागेश्वर स्वामी देवता पूजार्थं मम धृतक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य ततः ध्यानं पुष्पं తీసుకుని नमस्कारं చేసుకోండి ततः ध्यानं मातामानवरूपिणी सकलाधिशक्तिप्रभावाहिनी श्रीनागेश्वरगेहिनी शुभकरी वात्सल्य गंगाधरी ब्रह्मांडोज्वल दिव्य शक्तिरणसूयाख्यसमुल्लासिनी अर्कग्रामनिवासिनी विजयते विश्वामनी पावनी सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके
शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते श्री अनसूया समेत नागेश्वर स्वामिने नमः इति ध्यायामि। ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह इत्यावाहयामि। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहं श्री अनसूया नागेश्वराभ्यां नमः इत्यासनं समर्पयामि। ఇంట్లో పెట్టుకుంటారా ఇది మనం ఆసనం సమర్పయామి। అశ్వపూర్వామృతమధ్యాం హస్తనాథ ప్రబోధిని శ్రీయం దేవీమవక్వయే శ్రీర్వాదేవీ జుషతాం శ్రీ అనసూయా సమేత నాగేశ్వర స్వామినే నమః ఇది పాదయోః పాద్యం సమర్పయామి। నేను చూపించమంటారా? పాదయోః పాద్యం సమర్పయామి। तां संस्मृतां हिरण्यप्राकाराम् आर्द्रान्वलन्तीं वृद्धां दर्पजन्तीं पद्मे स्थितां मत्मवर्णान्तामिहोपक्वये श्रियम् इत्यस्तयोः अर्घ्यं समर्पयामि। ॐ चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे इति मुखे शुद्ध आचमनीयं समर्पयामि। उपचारिकस्नानम् आदित्यवर्णे तव सोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा न दन्तमायान्तराजाष्टबाह्या अलक्ष्मीः आपोहिष्ठामयो भवस्थान ऊर्जे दधातन महेरणाय चक्षसे यो वश्रवतपौरसस्तस्य भाजयते हनः वृषदीर्व मातरः अस्मा अरङ्गमामभोजस्य क्षया यजन्वथा आपो जनयथा जनः అనసూయా సమేత నాగేశ్వర స్వామినే నమః ఇది శుద్ధోదక స్నానం సమర్పయామి। స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి। వస్త్రం ఈ ఫలాలు కూడా పెట్టమంటారా రెండు? ఓం ఉపయుతమాన్ దేవ సఖః కీర్తిశ్చ మరిణా సహ ప్రాదుర్భూతోऽस्मि రాష్ట్రేऽस्मिन् కీర్తివృద్ధిం దదాతు మే సుమంగళీర్యం వధూరిమాగం సమేత పశ్యత సౌభాగ్యమస్యేతత్వాయాథాస్తం విపరేతన। అనసూయా సమేత నాగేశ్వర స్వామినే నమః ఇది కంచుక సహిత వస్త్రయుగ్మం సమర్పయామి। పంచక సహిత వస్త్రయుగ్మం సమర్పయామి। షట్విభాసాబలాన్ జ్యేష్ఠాం లక్ష్మీర్నాశయామ్యహం అభూతిమసమృద్ధిం చ సర్వాన్నిర్ణతమే గృహాత్ ఇది యజ్ఞోపవీతార్థే అక్షతాన్ సమర్పయామి। గంధం గంధద్వారాంధరాధర్షాం నిత్యపుష్టాంగరీషిణీం ఈశ్వరేకం సర్వభూతానాం తామిహోపక్వయే శ్రియం ఇది పరిమళ శ్రీగంధాన్ ధారయామి। మనసః కాపమాగోదం వాచ సత్యమసీమహి వశోనాకో రూపవన్నస్య వయే శ్రీశ్రయదా యశః। అనసూయా సమేత నాగేశ్వర స్వామినే నమః అలంకరణార్థే ఆభరణార్థే हरिद्रा कुंकुम विलेपनं समर्पयामि। अथ पुष्पैः पूजयामि अक्षतैः पूजयामि कुंकुमैः पूजयामि अथांगपूजां च करिष्ये। ओं सुकुमारपावनपादाब्जाये नमः। सुकुमारपावनपादाब्जाय नमः। पादौ पूजयामि गुरुगुल्फाय नमः। गुल्फौ पूजयामि सुरसरजानुद्वयाय नमः। धारणे पूजयामि सुजघनाय नमः। जघनं पूजयामि सम्हेन्द्रमध्यमाय नमः। कटिं पूजयामि गम्भीरनाभये नमः। नाभिं पूजयामि ब्रह्माण्डोदराय नमः। उदरं पूजयामि विशालहृदयाय नमः। हृदये पूजयामि सर्वजीवसञ्जीवनक्षेरदाय नमः। स्तनौ पूजयामि वरदाभयहस्ताय नमः। हस्तौ पूजयामि कमनीयभुजान्विताय नमः। भुजौ पूजयामि कम्बुकण्ठे नमः। कण्ठं पूजयामि प्रसन्नवदनाय नमः। मुखं पूजयामि नासाभरणाभरणनासिकाय नमः। नासिकां पूजयामि करुणाकटाक्षवीक्षणाय नमः। नेत्रे पूजयामि कुङ्कुमोज्ज्वलललाटाय नमः। ललाटं पूजयामि श्रीमात्रे नमः। शिरः पूजयामि श्री अनसूया समेत नागेश्वर स्वामिने नमः। सर्वाण्यङ्गानि पूजयामि। ओम ऐं क्लीं ह्रीं श्रीं ओम श्री अनसूया महादेव्यै नमो नमः। ओम ऐं क्लीं ह्रीं श्रीं ओम अनसूयायै नमः। ओम जगन्मात्रे नमः। ओम केवलायै नमः। ओम सकलावन्ये नमः। नव्याय नमः। नागेशवत्ये नमः। साध्ये नमः। ओम हृद्ये नमः। वत्सलाय नमः। मन्नवान्पजायै नमः। ओम मायायै नमः। ओम महितायै नमः। ओम ललिताकृतये नमः। ओम ब्रह्माण्डपावन्ये नमः। ओम ब्राह्मे नमः। ओम ब्रह्मण्यायै नमः। ओम ब्रह्मरूपिण्ये नमः। ओम रंगाम्बिकासुतायै नमः। ओम रम्यायै नमः। ओम राजराजेश्वर्यै नमः। ओम क्षमायै नमः। ओम सदानन्दायै नमः। ओम सदाकारायै नमः। चिद्वेद्याय नमः। कवरीस्थितायै नमः। ओम बाटलाङ्गे नमः। ओम पापघ्ने नमः। ओम पराङ्गे नमः। ओम पुण्यदर्शनायै नमः। अव्यगर्भाय नमः। मार्त्यभारघ्ने नमः। गम्यायै नमः। ओम अगम्यायै नमः। ओम श्रुतिस्तुतायै नमः। ओम सरस्वत्यै नमः। ओम जगद्धात्रे नमः। ओम भर्त्रे नमः। ओम हन्त्रे नमः। शिवेक्षणायै नमः। ओम हृद्यायै नमः। ओम उदारहृदयायै नमः। ओम सदयायै नमः। ओम जगदीश्वर्यै नमः। ओम लक्ष्मे नमः। ओम लालनालोलायै नमः। ओम बालायै नमः। ओम श्रीलायै नमः। ओम निश्चलायै नमः। ओम महोदर्ये नमः। ओम महाशक्त्यै नमः। ओम माधव्ये नमः। ओम महोदयायै नमः। ओम दुर्गायै नमः।
ओम दुर्गमचारित्राय नमः ओम दुःखघ्ने नमः ओम दौष्टवारण्ये नमः ओम धीराय नमः ओम गंभीराय नमः ओम गंभीरवचनाय नमः ओम अपारशक्तिदाय नमः ओम गुणातीताय नमः ओम गुणाधाराय नमः ओम कांतिदाय नमः ओम ध्वान्तरूपिण्ये नमः ओम सर्वस्थिताय नमः ओम सर्वदृश्याय नमः ओम सकलाय नमः ओम सर्वभाविताय नमः ओम प्रेमार्द्राय नमः ओम प्रेमरूपाय नमः ओम प्रियाम्बाय नमः ओम प्रियभर्तृकाय नमः ओम प्रेमर्षजनन्ये नमः ओम प्रेष्ठाय नमः ओम प्रेमदाय नमः ओम प्रियपुत्रकाय नमः ओम अन्नपूर्णाय नमः ओम जगत्पूर्णाय नमः ओम पूर्णचन्द्रार्णाय नमः ओम शिवाय नमः ओम सदापूर्णाय नमः ओम सुवर्णाभाय नमः ओम वशन्ये नमः ओम यशस्विन्ये नमः ओम अभिषेकप्रियाय नमः ओम आद्याय नमः ओम प्रसन्नाय नमः ओम भर्तृसेविन्ये नमः ओम प्रशान्ताय नमः ओम परमर्षेड्याय नमः ओम परमाय नमः ओम परात्पराय नमः ओम श्रुतिसीमन्तकलिताय नमः ओम शुद्धाय नमः ओम बुद्धाय नमः ओम सुभाषण्ये नमः ओम विश्वसम्मोहिन्ये नमः ओम विद्याय नमः ओम विशिष्टाय नमः ओम विश्वरूपिण्ये नमः ओम बाधाप्रियाय नमः ओम अनलाश्लिष्टाय नमः ओम गदाभीष्टाय नमः ओम महिचुम्बिताय नमः ओम अपूर्वचारित्राय नमः ओम अग्नजाय नमः ओम विचित्राय नमः ओम विश्ववन्दिताय नमः ओम श्री अनसूया महादेव्यै नमो नमः ओम ऐं क्लीं ह्रीं श्रीं ओम श्री अनसूया महादेव्यै नमो नमः ओम ऐं क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः श्री अनसूया समेत नागेश्वर स्वामिने नमः इति नानाविध परिमल पत्र पुष्प अक्षतान् समर्पयामि अक्षतान् समर्पयामि धूपम् रजन्तु स्निग्धानि च कलितव समे गृहेण च देवी मातरं श्रियं वा सयमे कुले धूरसधूर्वधूर्वन्तन्धूर्वतयोस्मान् धूर्वतन्धूर्वयं वयं धूर्वामस्मन् देवानामसि धूपमाघ्रापयामि आर्द्रां मुष्करणीं मुष्टिं सवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः इति साक्षात् स्थापितदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् అవి కూడా తీసుకోవాలి ఆ ప్యాకెట్ కూడా తీసుకుంటారు ఓకే సార్ అత్తయ్య బరువుగా పట్టుకోగలవా ओम आर्द्राय करणीं विष्णुं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओं भूर्भुवस्सुवः सत्यं वर्तेन परिषुञ्चामि अमृतमस्तु अमृतोपसर्मसे श्री अनसूया समेत नागेश्वर स्वामिने नमः यदा भागे श्रोतफलसहित नारिकेलखण्डसहित उडान्नं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये अमृतपानीयं समर्पयामि अमृताभिधानमसि उत्तरापोषणं समर्पयामि उत्तरापोषणं हस्तो प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलं ओम ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान विन्देजं पुरुषामहम् अनसूया समेत नागेश्वर स्वामिने नमः इति ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि नीराजनम् ओम सम्राजन्त विराजन्त भिक्षरेर्यातना गृहे लक्ष्मीरास्तस्य यामखेतयामासकं सृजामसि
हिरण्यपात्रं मधोः पूर्णं ददाति मधव्योधानीति एकधा ब्रह्मण उपहरति एकथैव यजमानः विश्वेशो दधाति हरिय प्रजां मे गोपाय अमृतत्वाय धीमसे यादाञ्जनित्यमानाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय हरसमन्नमिहायुषे तदद्भायोऽसि तदनो अभिषन्नस्तुतिं कृणु तद्दुस्य वशोन्मे गोपाय विपादो ये चतुष्पदः अष्टासभास्तजहिताग्ने वेदैकसभा सुगाः सप्रतसभां मे गोपाय वेदसभ्याः सभासदः तान्द्रियावतः कुरु सर्वमायुरुपासताम् అనసూయ సమేత నాగేశ్వర స్వామినే నమః ఆనంద దివ్యమంగళ నీరాజనం సందర్శయామి నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నమస్కరోమి హర నమః పార్వతీపతయే హర హర మహాదేవ హర మాతృశ్రీ అనసూయ మహాదేవికి జై జగత్పిత నాన్నగారికి జై ఓం జాతవేదసే సర్వామ సోమమరాధీయతో నిదహాతివేదః सरः परशततु दुर्गान् विश्वानावैव सन्धुन्दरताद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीगो शरणमहं प्रपद्ये सुतरसतरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्तिभिर्त दुर्गान् विश्वा कोष्ठपृथ्वी बहुलान उर्वे भवातोकाजतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननावादुर्जातुमर्षि अग्ने अत्रिवन्मनसा कृणानो अस्माकं बोध्यपिता तनूनां ऋतनाजुतकंसाहमानमुक्रमग्निगोः वेमवरमात् सधस्तादु सनः परशतत दुर्गान् विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषकमेभ्यो अध्वरेषु सनाजहो दानव्यश्चदत्सि स्वाञ्चा आज्ञेतरपं विप्रयस्वात्मभ्यं जसो भगवायजस्व गोभिर्जुष्टमजिजो निषिग्धन्तवेन्द्रविष्णोरुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौभाषमभीतिमुद्रां करेर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते नागेश्वराय विद्महे अनसूयेश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् जगदम्बायै च विद्महे नागेशपत्नी च धीमहि तन्नो अनसूया प्रचोदयात् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्री अनसूया समेत नागेश्वर स्वामिने नमः तपद्विजयश्रडार्पिन्दयोः वेदोक्तदिव्यसवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि जातानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवि शरणागतवत्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो महेश्वरी परमेश्वरी श्री अनसूया समेत नागेश्वर स्वामिने नमः मनसा आत्मप्रदक्षिण नमस्कारान् समर्पयामि प्रार्थनापूर्वक नमस्कारान् समर्पयामि पुनः पूजां च करिष्ये पुनः पूजां च करिष्ये तत्रमाच्छादयामि चामराभ्यां वीदयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वानारोहयामि गजानारोहयामि शकटानारोहयामि समस्तराजोपचार भक्त्योपचार शक्त्योपचार शास्त्रोपचार वेदोपचार समस्त सर्वोपचार पूजां समर्पयामि अक्षतरो नीलु विడిచిపెట్టండి तपः पूजा क्रियादिषु योनं सम्पूर्णदा याति सद्योवन्दतमुच्यतम् अन्तरहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं ततस्तुते अनेन श्री अनसूया समेत नागेश्वर स्वामी देवता दिव्य कल्याण महोत्सवाङ्गत्वेन प्रथमदिवसे यथाशक्ति श्रीसूक्तविधानेन ध्यान आवाहनादि षोडशोपचार पूजेन भगवान् भगवती सर्वात्मिका एतत्फलं श्री अनसूया समेत नागेश्वर स्वामी देवता दिव्य चरणारविन्दार्पणमस्तु अनसूया समेत नागेश्वर स्वामी देवता सुप्रीत सुप्रसन्ना वरदा भवन्तु अनसूया समेत नागेश्वर स्वामी देवता प्रसादं शिरसा गृह्णामि सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरत मे पापं दूर्वादु स्वप्ननाशनि अनसूया समेत नागेश्वर स्वामी देवता दिव्य प्रसाद फल सिद्धिरस्तु